गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् श्रीमहागणाधिपतये नमः। अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप्-छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निक्रतुजरमायामिष्टकायागुंसतरुद्रीये जपाभिषेके विनियोगः। नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। मयो भवे च दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः। नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्याम् नमः। मयस्कराय च निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः। शिवकराय च सर्वकृत्वात्मने करतलकरपृष्ठाभ्याम् नमः। नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः। मयो भवे च दर्शपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषट्। मयस्कराय च निरूढपशुबन्धात्मने कवचाय हम्। नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट्। शिवतराय च सर्वकृत्वात्मने हस्ताय फट्। भूर्भुवस्सुवरोमिति दिग्बन्धः जानम् आपातालनभस्तरान्तभुवनब्रह्माण्डमाभिस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः स्तोत्राप्लुतमेकमीशमनिशम् रुद्रानुवाकाञ्जपन् जाये दीक्षितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेत् शिवम्। ब्रह्माण्डम् व्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमालासु ललितवपुषशाम्भवामूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो वैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या तरिषः शिवतमा शिवम् बभूवते धनुः शिवाचरव्या यातपतया न रुद्रमृडया या ते रुद्रशिवा तनोरघोरा पापकाशिनी त्वया नस्तनुभाषन्तमया गिरिशन्ताभिजागसीः यामिषम् गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरुमाहि पुंसीः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मकुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्याभिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असंयस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुम् रुद्रा अभितो दिक्षुः श्रिताः सहस्रशो वैशाखुम् हेणयीमहे असंयोभसर्पतिनीलग्रीभो विलोहितः उदैनम् गोपा अदृशन्नदृशन्नुदहार्यः उदैनम् विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानो हन्तेभ्यो करम् नमः प्रमञ्जधन्वनस्त्वमुभयोरात्मयोर्जाम् याश्च देहस्त इषवः पराता भगवो भव
प्रत्यधनुष्वगं सहस्राक्षसतेषु धे निशील्य शय्यानां मुखा शिवो नः सुमना भव विद्यन्धनः कपर्दिनो विशल्यो बाणवागुम्भुता अनेशन्धस्येषव आहुरस्य विषङ्गधिः या ते हेतर्मेढुष्टमहस्ते बभूव ते धनुः तयास्मानुष्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अधो यैषुधिस्तभारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिराग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिशीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्येत्यै जगतां पतये नमो नमो रुद्राय तकाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय कम्पयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण युषिमते तस्कराणां पतये नमो नमो वञ्चते प्रतिवञ्चते सायूनां पतये नमो नमो निजेरवे परिचरायारण्यानां पतये नमो नमः श्रुकाविभ्यो जिघागुंसभ्यो उष्णतां पतये नमो नमो शिमध्यो नक्तञ्जरभ्यः प्रकुन्दानां पतये नमो नमः उष्णीषिणे गिरिजराय पुरुञ्जानां पतये नमो नमः विष्णुभ्यो धन्वामिभ्यश्च वो नमो नमः आतङ्कानेभ्यः प्रतितधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विश्रुभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभावदिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपदिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिकुम्भवेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निधारेभ्यश्च वो नमो नमः इषकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यः शनिभ्यश्च वो नमो नमः ह्यस्वपदिभ्यश्च वो नमः
नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः प्रवर्तिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च शिपिभिष्टाय च नमो मेधुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊन्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिशल्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्रोत्याय चावधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरधाय च नमः शूराय चामभिन्नते च नमो धर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृताय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे च सुधिमते च नमस्तीक्ष्णे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पच्छाय च नमः काट्याय च नीत्याय च नमः सूत्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीक्षाय च कूर्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः शिष्याय च भेम्याय च नमः शिखत्याय च प्रवाह्याय च नमः हिरण्याय च प्रवत्स्याय च नमः क्रिगंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गुह्याय च नमः स्तल्प्याय च गेह्याय च नमः कार्याय च गह्वरेष्ठाय च नमो आर्तदय्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोभ्याय च लभ्याय च नमः ऊर्व्याय च शून्याय च नमः पन्याय च पन्नसज्जाय च नमो प्रमाणाय चाभिज्ञते च नमः आक्षितते च प्रक्षितते च नमो वह्किर्येभ्यो देवानागुंहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्भत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीभक्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माहेर्मा रोमो येषाम् किञ्चनाममत याते रुद्रशिवा तनोः शिवाभिस्वाह भेषजी शिवा रुद्रस्य भेषजी तया नामृणजीवसे इमागुम् रुद्राय तपसे कभद्दिने क्षयद्वीराय प्रभामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृणानो रुद्रोतनामयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छञ्जयाश्च मनुरायये भिता तदस्यामतव रुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकम् मानवुक्षन्तमुदमानवुक्षितम् मानो धीः पितरम् मोतमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुष्मानो गोषुमानो अश्वेषु वीरिषः वीरान्मानो रुद्रभामिनो मधीर्हविष्मन्तो नमसा विधेमते
आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाजनो अधिजदेव ब्रूह्यथा जनस्यन्मयच्छद्विवर्हाः स्तुहि श्रुतङ्गर्तसदं युवानम् अग्निनेत्राय घोरसंहारः सकललोकाय सर्वभूताय सत्यसाक्षात्करा ॐ शिवोऽहम् ॐ शिवोऽहम् रुद्रनामं भजेऽहम् हर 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 महादेव रुद्राय च नमस्ताम्राय च रुणाय च नमः शृङ्गाय च वसुपतये च नमः उग्राय च भीमाय च नमो हत्ये वधाय च धूरे वधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च अंड ब्रह्मांड कोटि अखिल परिपालना पूरणा जगत्कारणा सत्यदेव देव प्रिया वेद वेदार्थ सारा यज्ञ यज्ञोमया निश्चला दुष्ट निग्रह सप्तलोक संरक्षणा सोम सूर्य अग्निलोचना श्वेत ऋषभ वाहना शूलपाणि भुजंग भूषणा परशुहस्त नमः ॐ शिवोऽहम् ॐ शिवोऽहम् रुद्ररूपं भजेऽहम् भजेऽहम् ॐ शिवोऽहम् ॐ शिवोऽहम् रुद्रनामं भजेऽहम् भजेऽहम् जटाटवीकलज्जल प्रवाह पावितस्थले गलेवलम्ब्य लम्बिताम्भुजङ्ग तुङ्गमालिकां डमड्डमड्डमड्डमन्निनादवड्डमर्वयं चकार चण्डताण्डवं तनोतु नः शिव शिवं जटाकटाः सम्भ्रम भ्रमन्निलिम्प निर्झरी विलोलवीचि वल्लरी विराजमानमूर्धनि धगद्धगद्धगज्ज्वलल्ललाटपट्टपावके किशोर चन्द्रशेखरे रतिप्रदीक्षणं मम शिवं शिवं शिवं
धरेन्द्र नन्दिनी विलास बन्धु बन्धुरस्फुरद्दिगन्त सन्तति प्रमोदमान मानसे कृपा कटाक्ष धोरणी निरुद्ध दुर्धरापदि क्वचित् दिगम्बरे मनो विनोद मे तु वस्तु निर्जटाभुजङ्ग पिङ्गल स्फुरत्फणामणि प्रभा कदम्ब कुङ्कुमद्रव प्रलिप्त दिग्वधू मुखे मदान्ध सिन्धुरस्फुरत्वगुत्तरीय मेदुरे मनो विनोदमद्भुतं बिभर्तु भूतभर्तरी ॐ शिवं शिवं शिवम् ॐ शिवं शिवं शिवम् सहस्रलोचन प्रभत्य शेषलेख शेखर प्रसून धूलि धोरणी विधूसराङ्घ्रिपीठ भुजङ्ग राजमालयानि बद्ध जाट जूटक श्रियै चिराय जायतां चकोर बन्धुशेखर ललाट चत्वरज्वल धनञ्जय स्फुलिङ्गमा निपीत पञ्चसायकं नमन्निलिम्बनायकं सुधामयूखलेखया विराजमान शेखरं महाकपालि सम्पदे शिरोजटालमस्तु नाकरालभालपट्टिका धगद्धगद्धगज्ज्वल धनञ्जयाहुतीकृत प्रचण्ड पञ्चसायके धराधरेन्द्र नन्दिनी कुचाग्र चित्रपत्रक प्रकल्पनैक शिल्पिनी त्रिलोचने रतिर्ममा शिवं शिवं शिवम् ॐ शिवं शिवं शिवम् नवीन मेघमण्डली निरुद्ध दुर्धरस्फुरत् कुहूनिशीथिनी तमः प्रबन्धबद्ध कन्धर निलिम्ब निर्झरीधरस्तनोतु कृत्ति सिन्धुर कलानिधान बन्धुर श्रियं जगद्धुरन्धर प्रफुल्ल नील पंकज प्रपंच कालिमा प्रभ वलंबि कंठ गंधलि रुचि प्रबद्ध कंधरं वरच्चिदं पुरच्चिदं भवच्चिदं मकच्चिदं गजच्चिदांग कच्चिदं तमंत कच्चिदं भजे अखर्व सर्व मंगला कला कदम्ब मंजरी रस प्रवाह माधुरी विजृंभणा मधुव्रतम स्मरांतकं पुरांतकं भवांतकं मखांतकं गजांतकांगकांतकं तमंतकांतकं भजे जयवदभ्र विभ्रम भ्रमध्वजंगमश्वसद्विदीर्घमत्क्रम स्फुरत्कराल भाल हव्यवाट धिमिद्धिमिद्धिमिध्वनन् मृदंग तुंग मंगल ध्वनिक्रम प्रवर्तित प्रचंड तांडव शिव शिवं शिवं शिवम् ॐ शिवं शिवं शिवम् दृष्ट्विचित्रदल्पयोर्भुजङ्गमपिकस्रजु गरिष्ठरत्नलष्टयो सुहृद्विपक्षपक्षयो तृणारवीन्द्र चक्षुषो प्रजामही महेन्द्रयो समं प्रवृत्तिकदा सदा शिवं भजाम्यहम् निलिम्प निर्झरे निकुंज कोटरे वसन् विमुक्त दुर्मति सदा शिरस्त मंजलिन् वहन् विमुक्त लोल लोचनो ललाम भाल लग्न शिवेति मंत्रमुच्चरन् कदा सुखी भवाम्यहम् इमं हि नित्यमेव मुक्त मुक्तमोत्तमं स्तवं पठन् स्मरन् ब्रुवन्नरो विशुद्धिमेति सन्ततं हरे गुरौ सुभक्तिमाशु याति नान्यथा गतिं विमोहनं हि देहिनां शुशङ्करस्य चिन्तनम् शिवं शिवं शिवम् ॐ शिवं शिवं शिवम् ॐ शिवं
शिवं शिवं ॐ शिवं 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 ॐ शिवं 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 ॐ शिवं शिवं शिवम् वराहरूपं दैववरीष्टं वरस्मितवदनं वज्रदन्तधर रक्षाकवचम् शिवसम्भूत भुवि संजात ನಂಬಿದವಗಿಂಬು ಕೊಡುವವನೀತ ಸಾವಿರ ದೈವದ ಮನ ಸಂಪ್ರೀತ ಬೇಡುತ್ತ ನಿಂದೆವು ಆರಾಧಿಸುತ್ತ
जटाटवी कलज्जल प्रवाह पावितस्थले गलेवलम्ब्य लम्बिताम्भुजङ्ग तुङ्गमालिकां डमड्डमड्डमड्डमन्निनादवड्डमर्वयं चकार चण्डताण्डवं तनोतु नः शिव शिवं जटाकटाह सम्भ्रम भ्रमन्निलिम्प निर्झरी विलोलवीचि वल्लरी विराजमानमूर्धनि धगद्धगद्धगज्ज्वलल्ललाटपट्ट पावके किशोर चन्द्रशेखरे रति प्रतीक्षणं मम ॐ शिवं शिवं शिवम् ॐ शिवं शिवं शिवम् धराधरेन्द्र नन्दिनी विलास बन्धु बन्धुरस्फुरद्दिगन्त सन्तति प्रमोदमान मानसे कृपा कटाक्ष धोरणी निरुद्ध दुर्धरापदी क्वचित् दिगम्बरे मनो विनोद मे तु वस्तुनि जटाभुजङ्ग पिङ्गल स्फुरत्फणामणि प्रभा कदम्ब कुङ्कुमद्रव प्रलिप्त दिग्वधूमुखे मदान्ध सिन्धुरस्फुरत्वगुत्तरीय मेदुरे मनो विनोदमद्भुतं बिभर्तु भूतभर्तरी ॐ शिवं शिवं शिवम् ॐ शिवं शिवं शिवम् सहस्रलोचन प्रभत्य शेषलेख शेखर प्रसून धूलि धोरणी विधूसराङ्घ्रिपीठ भुजङ्ग राजमालया निबद्ध जाट जूटक श्रियै चिराय जायतां चकोर बन्धुशेखर ललाट चत्वरज्ज्वल धनञ्जय स्फुलिङ्गमा निपीत पञ्चसायकं नमन्निलिम्पनायकं सुधामयूखलेखया विराजमान शेखरं महाकपालि